अथ द्वितीयोऽध्यायः विनियोगः। ॐ मध्यमचरित्रस्य विष्णुऋषिः महालक्ष्मीदेवता उष्णिक्छन्दः शाकम्भरीशक्तिः दुर्गाबीजं वायुस्तत्त्वं यजुर्वेदः स्वरूपं श्रीमहालक्ष्मीप्रीत्यर्थं मध्यमचरित्रजपे विनियोगः। ध्यानम्। ॐ अक्षस्रक्परशुं गदेशुकुलिशं पद्मं धनुषकुण्डिकां दण्डं शक्तिमसिं चचर्मजलजं घण्टां सुराभाजनं शूलं पाशशुदर्शने च ददतिं हस्तैः प्रसन्नाननां सेवे शैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थितान्। ॐ ह्रीं ऋषिरुवाच देवासुरमबुद्युद्धं पूर्णमब्धशतं पुरा महिषेऽसुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवानिन्द्रो भुन्महिषासुरः ततः पराजिता देवा पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रे स गरुडध्वजौ यथावृतं तयोस्तद्वन् महिषासुरचेष्टितं त्रिदशा कथयामासुर्देवा विभवविस्तरं सूर्येन्द्राग्न्यलिलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति स्वर्गान् निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मनान् एतद्वा कथितं सर्व मम रारिविचेष्टितं शरणं व प्रपन्नास्मो वधस्तस्य विचिन्त्यताम् इत्थं निशम्य देवानां वाचां श्रीमधुसूदनः चकारकोपं शम्भुश्च भ्रुकुटिकुटिलाननौ ततोऽतिकोपपूर्णस्य चक्रीडो वदनात् ततः निश्चक्राममहत्तेजो ब्रह्मणशङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैकं समगच्छत अतीव तेजसा कूटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेज सर्वदेवशरीरजम् एकस्थं तदन्भुन्मारी व्याप्तलोकत्रयं त्विषा यदभूच्छाम्भवं तेजस्तेनाजायत तन्मुखं यं येन चाभवन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यं चैन्द्रेण चाभवत् वारुणेन च जङ्घोरो नितम्बत्तेजसा भुव ब्रह्मणस्तेजसा पादौ तदङ्गुल्योर्कतेजसा वसूनां च कराङ्गुल्य कौबेरेण च नासिका तस्यास्तु दन्ताः सम्भूता प्राजापत्येन तेजसा नयनत्रितयं यज्ञे तथा पावकतेजसा भ्रुवौ च सन्ध्ययस्तेजा श्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसा शिवान् ततः समस्तदेवानां तेजोराशिसमुद्भवां तां विलोक्य मुदं प्रापो रमरा महिषार्दिदा
शूलं शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकधृक् चक्रं च दत्तवान् कृष्ण समुत्पाद्य स्वचक्रत शङ्खं च वरुणशक्ति ददौ तस्यै हुताशन मरुतो दत्तवांश्चापं वाणपूर्णे तथेषुधे वज्रमिन्द्रसमुत्पाद्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावदात् गजात् कालदण्डाद्यमोदण्डं पाशं चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलुं समस्तरोमकूपेषु निजरश्मिन् दिवाकर कालश्च दत्तवां खड्गं तस्याच्चर्म च निर्मलं क्षीरोदश्चामलं हार मजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नुपुरौ विमलौ तद्वद् ग्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्ताश्वाङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चातिनिर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यं च दंशनम् अम्लान पङ्कजां मालां शिरस्यूरसि चापरम् अददज्जलधि तस्यै पङ्कजं चातिभोजनम् हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददावशून्यं सुरया पानपात्रं धनाधिप शेषश्च सर्वनागेशो महामणिविभूषितं नागहारं ददौ तस्यै धत्तेय पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननादोच्चैः षट्टाः सम्मुहुर्मुहुः तस्यानादेन घोरेण कृष्णमापुरितं नवः अमायतातिमहता प्रतिशब्दो महानभूत् चक्षुभुः सकलालोका समुद्राश्च च कंपिरे चचाल वसुधा चेलु सकलाश्च महीधरा जयेति देवाश्च मुदा तामुचु सिंहवाहिनीं तुष्टुभुर्मुनयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः सन्नद्धाखिलसैन्यास्ते समुत्स्थुरुदायुधा आकिमेतदिति क्रोधा दाभाष्य महिषासुरः अभ्यधावत तं शब्दमशेषैरसुरैर्वृतः सददर्श ततो देवीं व्याप्तलोकत्रयं त्विषा पादाक्रान्त्या नतभुवं किरीटोल्लिखिताम्बरं क्षोभिताशेषपातालां धनुर्जानीष्वनेन तां दिशो भुजसहस्रेण समस्ता व्याप्तसंस्थितान् ततः प्रववृते युद्धं तया देव्या शिरद्विषां शस्त्रास्त्रैर्बहुधा मुक्तैरादिभीतदिगन्तरं महिषासुरसेनानी शिक्षुराख्यो महासुरः युयुधे चामरश्चैन्य चतुरङ्गबलान्वितः रथानामयुतैः षड्भिः रुद्राख्यो महासुरः अयुध्यतायुतानां च सहस्रेण महाहनु पञ्चाशदभिश्च नियुतैः रसिलोमा महासुरः अयुतानां शतैः षड्भिर्बाष्कलो युयुधे रणे गजवाजिसहस्रौघैः रनेकैः परिवारितः वृतो रथानां कोट्या च युद्धे तस्मिन्न युध्यत बिडालाख्यो युतानां च पञ्चाशद्भिरथायुतैः
युयुधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुतसो रथनागहयैर्वृतान् युयुधो संयुगे देव्या सह तत्र महासुरा कोटिकोटिसहस्रैस्तो रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्राभुन्महिषासुरः तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युयुधो संयुगे देव्या खड्गैः परशुपट्टिशैः केचित् च चिक्षिपुः शक्ति केचित् पाशां तथा परे देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमु सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी अनायतानना देवी स्तूयमाना सुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी कोऽपि क्रुद्धो धृतशठो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्वि बहुतासनं निःश्वासान् मुमुचे यांश्च युद्धमानारणेऽम्बिकान् त एव सद्य सम्भूता गणा शतसहस्रशः युयुधुस्ते परशुभे बिन्दिपालाशिपट्टिशैः नाशयन्तो सुरगणान् देवी शक्त्युपबृंहितान् अवादयन्त पटहान् गणाशङ्खांस्तथा परे मृदङ्गांश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघानमहासुरान् पातयामास चैवान्यान् घण्टाशनविमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्यान् कर्षयन् केचिद्विधा कृता तीक्ष्णैः खड्गपातैस्तथा परे विपोथिता निपातेन गदया भुवि सेरते वेमुश्च केचिद्रुधिरं मुसलेन वृषं हता केचिन्निपतिता भूमौ भिन्ना शूलेन वक्षसे निरन्तरा सरौघेण कृता चेचिद्रणाजिरे सेनानुकारिणः प्राणान् मुमुचुस्त्रिदशार्दनान् केषाञ्चिद्बाहवच्छिन्ना छिन्नग्रीवास्तथा परे शिरांसि पेतुरन्येषा मन्ये मध्ये विदारिताः विच्छिन्नजङ्घास्त्वपरे पेतुरुर्व्यां महाशुरा एकबाह्वक्षिचरणा केचिद्देव्या द्विधा कृता छिन्नेऽपि चान्ये शिरसि पतिता पुनरुत्थिता कबन्धायुयुधुर्देव्या गृहीता परमायुधा न नृतृश्चापरे तत्र युद्धे तुर्यलयाश्रिताः कबन्धच्छिन्नशिरसा खड्गशक्तिष्टिपाणया तिष्ठ तिष्ठेति भाषन्तो देवी मन्ये महाशुराः पातितैरथनागावैरसुरैश्च वसुन्धरा अगम्याशा भवत्तत्र यत्राभूत्समहारणः शोणितौघा महानद्या सद्यस्तत्र प्रशुश्रुवो मध्ये चासुरसैन्यस्य वारणासुरवाजिनां क्षणेन तन्महासैन्यमसुराणां तथाम्बिका निन्येक्षयं यथा वह्नि स्तनिडदारु महाचयं शतसिंहो महानाद मुत्सृजन्दुतकेसरान् शरीरेभ्यमरारीणा मशुनीवपि चिन्वति देव्या गणैश्च तैस्तत्र कृतं युद्धं महाशुरैः यथैषां तुतुसुरदेवा पुष्पवृष्टिमुचो दिवि। ओम जय जय श्री मार्कंडेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये नाम द्वितीयोत्सवः।